ज्ञानप्रसूनाम्बस्तोत्रं माणिक्याञ्चितभूषणां मणिवरां माहेन्द्रनीलोज्ज्वलां मन्दारध्रुवमाल्यभूषितकचां मत्तेब कुम्भस्तनीं मौलिस्तोमनुतां मरालगमनां माध्वीरसानन्दिनीं ध्याये चेतसि कालहस्तिनिलयां ज्ञानप्रसूनाम्बिकां श्यामां राजनिबाननां रतिहिताम् राजीवपत्रेक्षणां राजत्काञ्चनरत्नभूषणयुतां राज्यप्रधानेश्वरीं रक्षो गर्वनिवारणां त्रिजगतां रक्षैकचिन्तामनीं ध्याये चेतसि कालहस्तिनिलयां ज्ञानप्रसूनाम्बिकां कल्याणीं करिकुम्भबासुरकुचां कामेश्वरीं कामिनीं कल्याणाचलवासिनीं कलरवां कन्दर्पविद्याकलां कन् कञ्चाक्षीं कलबिन्दुकल्पलतिकां कामारीचित्तप्रियां ध्याये चेतसि कालहस्तिनिलयां ज्ञानप्रसूनाम्बिकां भावातीतमनः प्रभावभरितां ब्रह्माण्डभण्डोदरीं बालां बालकुरङ्गनेत्रयुगलां भानुप्रभावासितां बाष्वच्छेत्ररुचाभिरामननिलयां भव्यां भवानीं शिवां ध्याये चेतसि कालहस्तिनिलयां ज्ञानप्रसूनाम्बिकां वीणागानविनोदिनीं विजयिनीं वेतण्डकुम्भस्तिनीं विद्वन्द्वन्द्वितपादपद्मयुगलां विद्याप्रदां शङ्खम् विद, स्तुतिभवां वेदान्तवेद्यां शिवां ध्याये चेतसि कालहस्तिनिलयां ज्ञानप्रसूनाम्बिकां नानाभूषितभूषणादिविमलां लावण्यपातो निधिं कलरवां खातपत्रेक्षणां कर्पूरागर कुङ्कुमाङ्कितकुचां कैलासनाथप्रियां ध्याये चेत्सिकालहस्तिनिलयां ज्ञानप्रसूनाम्बिकां मञ्जीरां जितपादपद्मयुगलां माणिक्यभूषान्वितां भूषान्वितां मन्दारद्रुमञ्जीर मधु ज मधुचरी माधुर्यकेलिद्विरां मातङ्गी मदिरालसां करशुकां नीलालकालां कृतां ध्याये चेतिसि कालहस्तिनिलयां यानप्रसूनाम्बिकां कर्णालम्बितहेमकुण्डलयुगां कादम्बवीनीमुवाम् अम्बोजासनवासवादिविनुताम् मर्देन्दुभूषोज्ज्वलां कस्तूरी तिलकाभिरामनिटिलां गानप्रियां श्यामलां ध्याये चेतसि कालहस्तनिलयां ज्ञानप्रसूनाम्बिकां कौमारीं नवपल्लवाङ्ग्रियुगलां कर्पूरभासोज्ज्वलां गङ्गावर्तसमाननाभिकुहरां गाङ्गेयभूषान् भीतां चन्द्रा चन्द्रार्कानल चन्द्रार्कानलकोटिकोटिसदृशां चन्दार्कबिम्बाननां ध्याये चेतसि कालहस्तिनिलयां ज्ञानप्रसूनाम्बिकां बालादित्यनिबाननं त्रिनयनां बालेन्दुनां भूषितां नीलाकारसुकेशिनीं विलसितां नित्यान्नदानप्रदां शङ्खं चक्रवराभयं च ददतीं सारस्वतार्कप्रदां ताम्बोलिं त्रिपुरां शिवसेनसहितां ध्यायामि मूकाम्बिकाम् इति ज्ञानप्रसूनाम्बिकास्तोत्रं सम्पात्तम्